गजानन स्तोत्रम श्री गणेशाय नमः। कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषाम् अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्ने समे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः। उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते।
स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च। किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं। हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच, त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत्। धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरयमत्तस्त्वं दास्यामि भक्तियन्त्रितः। त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः, त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां। त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच, तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः। उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः, त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच, नमस्ते विघ्नराजाय, भक्तानां विघ्नहारिणे, अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते, बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां, तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने, चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां, शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां, समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च। किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं। हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच, त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत्। धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरयमत्तस्त्वं दास्यामि भक्तियन्त्रितः। त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः, त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां। त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय।
यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोस्तुते। गृत्समद उवाच। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच। नमस्ते विघ्नराजाय, भक्तानां विघ्नहारिणे, अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां, मनसे चामरेषु ते, बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय, मोहरूपाय देहिनां, तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां, संयोगानां निजात्मने, चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां, शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां, समेषु समरूपाय लंबोदर नमोस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च। किं स्तौमि तत्र देवेश, अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं, हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच। त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत्, धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरयमत्तस्त्वं दास्यामि भक्तियन्त्रितः। त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः। त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां, त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोस्तुते। गृत्समद उवाच। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच। नमस्ते विघ्नराजाय, भक्तानां विघ्नहारिणे, अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां, मनसे चामरेषु ते, बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय, मोहरूपाय देहिनां, तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां, संयोगानां निजात्मने, चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै
शक्ति रूपाय ते नमः आत्मनाम रवये तुभ्यं हेरंबाय नमो नमः आनंदानाम महाविष्णु रूपाय नेतिधारिणाम शंकराय च सर्वेषां संयोगे गणपाय ते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तुते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां अभेदभावेषु स्वानंदाय च ते नमः निर्मायिक स्वरूपाणां अयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शांति योग प्रदात्रे ते शांति योगमयाय च किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहं ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञान प्रकाशकः तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेशमे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोस्तुते गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुरवधाय च श्रीगणेशाय नमः कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवये तुभ्यं हेरंबाय नमो नमः आनंदानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां अभेदभावेषु स्वानंदाय च ते नमः निर्मायिक स्वरूपाणां अयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शांति योग प्रदात्रे ते शांति योगमयाय च किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहं ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति
वरं वरयमत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च। किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच। त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरयमत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय। यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच। तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः। त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति। तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीगणेशाय नमः। कपिल उवाच। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते
बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां अभेदभावेषु स्वानन्दाय च ते नमः निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहं ततस्तं गणनाथो वै जगादभक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेश मे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुरवधाय च श्रीगणेशाय नमः कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोऽस्तु ते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां अभेदभावेषु स्वानन्दाय च ते नमः निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रे ते
शांति योगमयाय च किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम् ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेशमे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत्प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुरवधाय च श्रीगणेशाय नमः कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषां अभेदभावेषु स्वानन्दाय च ते नमः निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहं ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेशमे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः
त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुरवधाय च श्री गणेशाय नमः। कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णु रूपाय नेतिधारिणां शंकराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लंबोदर नमोस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषां अभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणाम् अयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किम् स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच त्वया कृतं मदीयं यतस्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति। वरं वरय मत्तस्त्वं दास्यामि भक्तियन्त्रितः त्वत्समो न भवेत्तात तत्त्वज्ञानप्रकाशकः। तस्य तद्वचनं श्रुत्वा कपिलस्तमुवाचः त्वदीयामचलां भक्तिं देहि विघ्नेशमे परां त्वदीयभूषणं दैत्यो हृत्वा सद्यो जगामः। ततश्चिन्तामणिं नाथ तं जित्वा मणिमानय यदाहं त्वां स्मरिष्यामि तदात्मानं प्रदर्शय। एतदेव वरं पूर्णं देहि नाथ नमोऽस्तु ते। गृत्समद उवाच तस्य तद्वचनं श्रुत्वा हर्षयुक्तो गजाननः उवाच तं महाभक्तं प्रेमयुक्तं विशेषतः त्वया यत् प्रार्थितं विष्णो तत्सर्वं प्रभविष्यति तव पुत्रो भविष्यामि गणासुरवधाय च। श्रीमुद्गलपुराणे गजानन स्तोत्रम संपूर्णम। प्रिय भक्तों, सनातन ज्ञान के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, शेयर करें, लाइक करें एवं बेल आइकन के बटन को भी दबाएं। मिलते हैं एक और वीडियो में। जय श्री राम।